హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. టుడే వీడియో ఏంటంటే మా తాత వాళ్ళ ఇంట్లో సత్యసాయి బాబా పూజ జరుగుతుంది. సో అది వ్లాగ్ చేద్దాం అనుకుంటున్నా. మా తాత వాళ్ళ గద్వాలు సత్యసాయి పూజ అన్నమాట. సో చూద్దాం రండి. बभूवते धनुः शिवाशरव्याय तव तयानो रुद्रमृडया ज्ञाते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तनुभाषन्तमया गिरिशन्ताभिचाकशीः यानिशं गिरिशन्तमस्ते विभर्षस्तवे शिवाङ्गिरिक्रतां कुर्माहि पुंसे पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मनु सुमना असत् अध्यवोचदविभक्ता प्रथमो दैव्योऽभिषक् अलीगश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्र अर्णवुत प्रभ्यः सुमङ्गलः विविध्यन्तीभ्यश्च वो नमो नमोभयाभ्यश्च वो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो रागेभ्यो रागपतिभ्यश्च वो नमो गणेभ्यो गणपतिभ्यश्च वो नमो विरूपेभ्यो रथकारेभ्यश्च वो नमो कुलालेभ्यः कर्मारेभ्यश्च वो नमो पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो इषुभ्यो धन्वकृभ्यश्च वो नमो मृगयोभ्यः स्वनिभ्यश्च वो नमो स्वभ्यः
प्रजापतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः साम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे भदाय च दूरे भदाय नमो अन्ते च हरीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयो भवे नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेत्याय च कूल्याय च नमः शङ्करेमयश्चाम् दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं श्री साई कामक्रोधध्वंसिने नमः। ओम श्री साई कनकांबरधारिणे नमः। ओम श्री साई अद्भुतचर्या परमं विचित्रं लीला विभूति परमार्थ इष्टा विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात्। ॐ साईश्वराय विद्महे ॐ जय जगदीश हरे स्वामी सत्य साई हरे
మళ్ళీ ఒకసారి చెప్తా. జగదంబే దేవి భవాని కుమార జగన్నాథమ్మ కళ్యాణి కామనాంబ साई पत्ति ग्रामोद्भवाय नमः। ओम श्री साई पत्ति क्षेत्र निवासिने नमः। ओम श्री साई यशक्काय शिरडिवासिने नमः। ओम श्री साई जोड़ी आदिपल्ली सोमप्पाय नमः। ओम श्री साई भारद्वाज ऋषि गोत्राय नमः। ओम श्री साई भक्तवत्सलाय नमः। ओम श्री साई अपान्तर